நாராயணியம் 11வது தசகம். சனகாதியர்களுக்கு தர்சனம். क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय वैकुण्ठलोकं प्रभेदिरे मारुतमन्दिरे स मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वरा प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनं विवुक्षून् द्वास्तौ जयस्तान् विजयोऽप्यरुन्दां तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रसप्तौ भवदाश्रितौ तौ हरिस्मृतिर्नोऽस्मिति नेमतुस्तान् तदेददाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तान् अभिराममूर्त्या प्रसाय गीर्भिः सुवतो मुनीन्द्रान् अनन्यनाथावत पार्षदौ तौ संरम्भयोगेन भवैश्रीभिर्माम् उपेतम् इत्यार्तकृपं न्यगादीः त्वदीयभृत्यावत कश्यपातौ सुरारिवीरा उदितौ दितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथम् अशेषलोकं वृषानरुन्दां निजवासनान्दौ तयोर्हिरण्याक्ष महासुरेन्द्रो रणाय धावन्ननवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचार गर्वाद् विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेशयं स्वां भक्तैकदृश्य सकृपानिधे त्वं निरुन्दिरोगान् मरुदालये स. गुरुवायुरप्पा चरणं सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा.